वासनया प्रवर्तमाने अस्मिन् महते संसार चक्रे महते नाना योनिषु जनित्वा केनापि भाग्य विशेषेण इदानीं मनुष्यजन्म प्राप्तवतः मम जन्म प्रभुति एतत् क्षण पर्यन्तं कृतानां नवविध महापातक उपपातक आदीनां सद्यः अपनोदन द्वारा श्री रामचंद्र स्वामिनः कैंकर्यरूपं कन्यादानम् अहम् आचार्य द्वारा कारयिष्ये। महासंकल्पाన్ని మీ తరపున నేను చదివినట్టుగా మీ చేత సంకల్పం చెప్పాను. ఈ ఫలితం అంతా కూడా మీకు దక్కాలి. कन्यां कनकसम्पन्नां सर्वाभरणभूषितां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजिगीषया। कन्ये मे माग्रतो भूयात् कन्ये मे देव पार्श्वयोः विश्वम्भरा पञ्चभूता साक्षिणां सर्वदेवता। इमां कन्यां दधास्यामि विकृणान् तारणाय च प्रयतोऽहं प्रयश्चामि धर्मकामार्थसिद्धये। लक्ष्मीं रूपामिमां कन्यां तुभ्यं श्रीधररूपिणी। पुरः पूर्वोत्तरनामानुच्छार्या चतुर्वेदशाखाध्यायिनीं वासिष्ठमैत्रार्हे प्रवरान्वितवसिष्ठगोत्रोद्भवाय अजमहाराजब्रह्मणोत्रे रघुमहाराजब्रह्मणः पौत्राय दशरथमहाराजब्रह्मणः पुत्राय श्रीरामचन्द्रस्वामिने कन्यार्थिने वराय गौतमत्रयादशे प्रवरान्वितावूं गौतमसगोत्रोद्भवस्य स्वर्णरोममहाराजवर्मणो नप्त्री अश्वरोममहाराजवर्मणः पौत्री वीरत्रयकराजमहावर्मणः पुत्री अखिलदुष्यागाध्यादिनी चतुर्दशभुवनाधीश्वरी अखिलाण्डकोटिब्रह्माण्डनादिके तत्त्वस्वरूपिणी चन्द्रवंशप्रदीपिकां ॐ शरणागतसन्त्राणतत्परां चैतन्यस्थन्यकटाक्षविशेषणानुग्रहार्थिं साक्षात् श्रीमहालक्ष्मी स्वरूपिणी सीतामहालक्ष्मी नाम्नीम् इमां कन्याम् पतद्यष्टमन्त्रेण पुरः पूर्वोत्तरनामानुच्छार्य ततः तदनन्तरम् इदं प्रदास्यामि पितॄणां तारणाय वैति नमस्कृत्य ततः भूभूतानां करिष्येति संकल्प्य। ఈ కన్యాదానం జరిగినప్పుడు 16 మహాదానాలు చేయాలంటే ఈ 16లో ప్రత్యేకించి 4 దానాలు చేస్తే చాలు, 16 దానాలు చేయలేము. కాబట్టి ఒక 4 శ్లోకాలు చెప్తాను, చెప్పండి. భగవాన్ అంగేషు